श्रीमते रामानुजाय नमः। श्रीमते निगमान्त महादेशिकाय नमः। श्रीरङ्गनाथ पादुका सहस्रे फलपत्तदिः द्वात्रिंशि उपाख्यातं तथात्वेन वसिष्ठाद्यैर्महर्षिभिः उपायफलयो काष्ठाम् उपासे रामपादुकाम् उपाख्यातं तथात्वेन वसिष्ठाद्यैर्महर्षिभिः उपायफलयो काष्ठाम् उपासे रामपादुकाम् निविशेय निरन्तरं प्रतीतः त्रिदशानां विभवं तृणाय मत्वा सविदे तव देवि रङ्गभर्तुः पदलीला कमलं समुद्वहन्त्याः किमहं मणिपादुके त्वया मे सुलभे रङ्गनिधौ श्रियासनाते करणानि पुनः कदर्थयेयं कृपणाद्वारदुरासिकादिदुःखैः सकृदप्यनुभूय रङ्गभर्तुः त्वदुपलेशं मनोहरं पदाब्जम् अपुनर्भव कौतुकं तदैव प्रशमं गच्छति पादुके मुनीनाम् अपरस्परपातिनाममीषाम् अनिदं पूर्वनिरूढसन्ततीनां भरतव्यसनादनूनसीम्नां दुरितानां मम निष्कृतिस्त्वमासीः त्वदुपासनसम्प्रदाय विद्भिः समये सात्वत सेविते नियुक्ताः भरतव्रतिनो भवाम्बुराशिं कतिचित् काञ्चन पादुके तरन्ति अलमच्युत पादुके यतावत् भवति यच्च पदं त्वदेकदार्यम् इतरेतरभूषितं तदेतत् त्वितयं संवननाय चेतसो नः अनन्यसामान्यतया मुरारेः अङ्गेष्ववाप्तेषु किरीटमुख्यैः पादावनित्वं निजमेव भागं सर्वात्मसाधारणतां मनैषीः क्षमाश्रितानां मणिपादुके त्वां विपश्चितां विष्णुपदेऽप्यनास्तां कथं पुनस्ते कृतिनो भजेरन् वासादरं वासवराजधान्यां विमृश्य रङ्गेश्वर पादरक्षे वारक्रमं नूनमवारणीयम् पद्माग्रहेऽपि स्पृशति प्रतीता स्थूलेन रूपेण वसुन्धरा त्वाम् अभिरक्षसि त्वम् अनपायनिधिं मणिपादुके मधुभिदश्चरणम् अत एव देवि तदनन्यधनाः शिरसा वहन्ति भवतीं कृतिनः पदयुगमिव पादुके मुरारेः भवती विभूतिरकण्टका त्वयैव कथमिव हृदयानि भावुकानां त्वदनुभवात् उपजातकण्टकानि ज्ञानक्रिया भजन सीम विदूरवृत्ते वैदेशिकस्य तदवाप्ति कृतां गुणानां मौलौ ममासि मधुसूदन पादुके त्वं गङ्गे वहन्त पतिता विधिनैव पङ्कोः रङ्गेश्वरस्य यदिदं मणिपादरक्षे पादारविन्दयुगलं भवती समेतं पुंसाम् उपोषित विलोचन पारणार्थं क्षीरं तदेतदिह शर्करया समेतं कामादिदोषरहितं त्वदनन्यकामाः कर्मत्रयोदशविधं परिशीलयन्तः पादावनि त्वदनुषङ्गविशेषदृश्यम् ऐकान्तिनः परिचरन्ति पदं मुरारेः मौलौ स्थिता मखभुजाम् अथवा श्रुतीनां तद्रङ्गराजचरणावनि वैभवं ते अस्मादृशाम् अपि यदि प्रतितं ततः स्यात् सौलभ्यमम्ब तदिदं
तव सार्वभौमम् स्वप्नेऽपि चेत्त्वमसि मूर्धनि सन्निविष्टा नम्रस्य मे नरकमर्दनपादरक्षे तानेतदेतदिह देवि यतः समादौ सन्तो विदुस्तमपि तादृशबुद्धिगम्यम् बद्धाञ्जलिः परिचरन् नियमेन रङ्गे विश्राणिताच्युतनिधिं मणिपादुके त्वां कस्यापि कूनितदृशो दनिनः पुरस्तात् उत्थानयेय न कदापि करं विकोशम् त्वय्यर्पितेन चरणेन सदत्वभाजः पादावनि प्रतित सात्विक भावदृश्याः रङ्गेशवद्विदधते मुहुरङ्गहारान् रङ्गे महीयसि नटा इव भावुकास्ते येन स्थिता शिरसि मे विधिनाधुना त्वं तेनैव देवि नियतं मम साम्पराये लक्षीकरिष्यसि पदावनिरङ्गनाथं लक्ष्मीपदाम्बुरुहयावक पङ्कलक्ष्यम् हरिचरणसरोजे भक्तिभाजां जनानाम् अनुकरणविशेषैर् आत्मनैवोपहास्यम् परिणमय दयार्द्रा पादुके तादृशं मां भरत परिषदन्तर्वर्तिभिः प्रेक्षणीयम् दुरितमपनयन्ति दूरतः पादुके त्वं दनुजमतनलीलां देवतामानयन्ती अनितरशरणानाम् अग्रिमस्यास्य जन्तोर् अवशकरणवृत्तेर् अग्रदः सन्निधेयाः चरमनिगमगीते सप्ततन्तौ समाप्ते निजसदन समीपे प्रापयिष्यन् विहारम् ज्वलनमिव भवत्योः सम्यगारोपयेन्मां प्रथमवरणवश्य पादुके रङ्गनाथः पुनरुदरनिवासच्छेदनं सख्यसिन्धोः पुलिनमधिवसेयं पुण्यमा ब्रह्मलाभात् परिणमति शरीरे पादुके यत्र पुंसां त्वमसि निगमगीता शाश्वतं मौलिरत्नं बहुविध पुरुषार्थ ग्रामसीमान्तरेकां हरिचरण सरोज न्यासधन्यामनन्यः भरत समय सिद्धां पादुके भावयं स्वां शतमिह शरदस्ते श्रावयेयं समृद्धिम् तिलकयसि शिरो मे शौरिपादावनि त्वं भजसि मनसि नित्यं भूमिकां भावनाख्यां वचसि च विभवैस्वैर्व्यक्तिमित्तं प्रयाता तदिह परिणतं मे तादृशं भागधेयम् अजनिशिचिरमाधौ हन्त देहेन्द्रियादिः तदनु तदिकसन्नीश्वरोऽहं बभूव अत भगवत एवा भूव मर्तार्दिदानीं तव पुनरहमासं पादुके धन्यजन्मा त्वय्यायत्तौ भगवति शिलाभस्मनो प्राणधानात् आस्त्रीभालं प्रतित विभवौ पादपद्मौ मुरारेः तामेवाहं शिरसि निहिताम् अद्य पश्यामि दैवात् आत्माधारां जननि भवतीम् आत्मलाभप्रसूतिम्
कतङ्कारं लक्ष्मीकरकमलयोग्यं निजपदं निदद्याद्रङ्गेशः कुलिशकठिनेऽस्मिन् मनसि नः न चेदेवं मध्ये विशति दयया देवी भवति निजाक्रान्तिः शून्नस्मरशरशिखा कण्टकततिः क्रीडालौल्यं किमपि समये पादुके वर्जयन्ति निर्वेशं स्वं दिशसि भवति नातयो श्रीधरण्योः मामप्येवं जनय मधुजित् पादयोरन्तरङ्गं रङ्गं यासौ जनयसि गुणैर्भारती नृत्तरङ्गम् इति रङ्गधुरीण पादुके त्वं स्तुतिलक्ष्येन सहस्रशो विमृष्टा सफलं मम जन्म तावदेतत् यदिहाशास्य मतः परं किमेतत् मातस्वरूपमिव रङ्गपतेर्निविष्टं वाचामसीमनिपदावनि वैभवं ते मोहादभिष्टुतवतो मम मन्दबुद्धे बालस्य साहसमिदं दयया सहेताः ये नाम भक्तिनियताः कवयो मदन्ये मातस्तुवन्ति मधुसूदन पादुके त्वाम् लप्स्ये गुणांश विनिवेशित मानसानां तेषामहं सबहुमान विलोकितानि संघर्षयन्ति हृदयान्यसतां गुणांशे सन्तस्तु सन्तमपि न प्रतयन्ति दोषम् तद्रङ्गनाथ चरणावनिते स्तुतीनाम् एका परं सदसतोरिह साक्षिणी त्वम् इत्थं त्वमेव निजकेलिवशादकाशीर् इक्ष्वाकुनाथ पदपङ्कजयोरनन्या स्वीयं पदावनिमया सुमुखचरित्रम् सीतेव देवि सहजेन कवीश्वरेण ऋतुकवदन शङ्खस्पर्शनीत्या कदाचित् शिरसि विनिहितायाः स्वेन भूम्ना त्ववैव स्तुतिरियमुपजाता मन्मुखेनेति अद्धीयुः परिचरणपरास्ते पादुके पास्तदोषाः यति सीता भक्ति प्रणयमुखवाणी परिपणं पदत्राणस्तोत्रं हृदि बिभृतरङ्गक्षितिभृतः निरुन्दन् मादो यद्वा निरवधि सुधा निर्जरमुच वचो भङ्गीरेता न कथमनुरुन्दे सहृदयः जयति यति राजसूक्तिः जयति मुकुन्दस्य पादुकायुगली तदुभयदनास्त्रिवेदीम् अवन्द्ययन्तो जयन्ति भुवि सन्तः जयति यति राजसूक्तिः जयति मुकुन्दस्य पादुकायुगली तदुभयदनास्त्रिवेदीम् अवन्द्ययन्तो जयन्ति भुवि सन्तः इति श्री रंगनाथ पादुका सहस्रे फलपद्धतिः द्वात्रिंशि इति कवितार्किक सिंहस्य सर्वतंत्र स्वतंत्रस्य श्रीमद्वेंकटनाथस्य श्रीमद्वेदान्ताचार्यस्य कृतिषु श्री रंगनाथ पादुका सहस्रं समाप्तम्। कवितार्किक सिंहाय कल्याण गुणशालिने श्रीमते वेंकटेशाय वेदांत गुरवे नमः।